श्री अष्टलक्ष्मी स्तोत्रम् रथमध्यामश्वपूर्वा गजनाद प्रबोधिनीं साम्राज्यदायिनीं देवीं गजालक्ष्मीं नमाम्यहम्। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्या सन्धात्रीं धनलक्ष्मीं नमाम्यहम्। पृथ्वी गर्भमुद्भिन्ना नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपां च धान्यलक्ष्मीं नमाम्यहम्। न मात्सर्या न च क्रोधो न भीतिर्न च भेदधि यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम्। पुत्रस्वरूपेण पशुभृत्यात्मना स्वयं सम्भवन्ति च सन्तान लक्ष्मीं देवीं नमाम्यहम्। नानाविज्ञानसन्धात्रीं बुद्धिशुद्धिप्रदायिनीं अमृतत्वप्रदात्रीं च विद्यालक्ष्मीं नमाम्यहम्। नित्यसौभाग्यसौशील्यां वरलक्ष्मीं ददाति या प्रसन्नां स्त्रीणसुलभाम् आदिलक्ष्मीं नमाम्यहम्। सर्वशक्तिस्वरूपां च सर्वसिद्धिप्रदायिनीं सर्वेश्वरीं श्रीविजया लक्ष्मीं देवीं नमाम्यहम्। अष्टलक्ष्मीं समाहार स्वरूपां तां हरिप्रियां मोक्षलक्ष्मीं महालक्ष्मीं सर्वलक्ष्मीं नमाम्यहम्। दारिद्र्यदुःखहरणं समृद्धिमपि सम्पदां सच्चिदानन्दपूर्णत्वम् अष्टलक्ष्मी स्तुतिर्भवेत् इति श्री अष्टलक्ष्मी स्तुतिः सम्पूर्णम्।